श्रीगुरुभ्यो नमः। हरि ओम्। ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। महागणपतिसहस्रनामस्तोत्रम्। मुनिरुवाच कथं नाम्नां सहस्रन्तं गणेश उपदिष्टवान् शिवदन्तन्ममाचक्ष्वलोकानुग्रहतत्पर। ब्रह्मोवाच देवः पूर्वं पुरारातिः पुरत्रयजयोद्यमे अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायम् अप्रच्छदपरिश्रमम् सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं। सर्वविघ्नप्रशमनं सर्वकामफलप्रदं ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपति सहस्रनामस्तोत्रमालामन्त्रस्य गणेश ऋषिः महागणपतिर्देवता। नानाविधानि छन्दांसि हुमिति बीजं तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकं। सकलविघ्नविनाशनद्वारा श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। गजवदनमचिन्त्यन् तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशौ विघ्नराजं नमामि।